यजमानाय दृढपशूनां हिताशुमतिर्बभूथा यश्रद्धदाभिसन्ति देवा इति चतुष्पदे द्विपदे स्यवृणा मानो महान्तमुतमानो अर्भकं मानो वहन्तमुतमानो वक्षतः मानो हिंसीर्पितरम् मातरम् रुद्रमारीरिषो नः रुद्रस्यैनवकारेभ्यो संसूक्तमिलेभ्यः इदम् महास्येभ्यश्वभ्यो अपरन्नमः नमस्ते घोषिणीभ्यो नमस्ते वेशिणीभ्यः नमो नमस्कृताभ्यो नमः सम्मुञ्जतेभ्यः नमस्ते देवसेनाभ्यः स्वस्ति नो अभयञ्जनः स्वाहा ॐ श्रीं श्रियै नमः स्वाहा ॐ नमो नारायणाय स्वाहा ॐ ह्रीं उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं भद्रं मृत्युमृत्युञ्जमान्यः ह्रीं ॐ स्वाहा ॐ ह्रीं उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं भीषणं भद्रं मृत्युमृत्युञ्जमान्यः ह्रीं ॐ स्वाहा महामंगलजीराजदीपं समर्पयामि रक्षान् भाजयामि अस्तं प्रक्षाल्य समन्त्रपुष्पाञ्जलिः ॐ यज्ञेन यज्ञमायन्तदेवास्तानि धर्माणि प्रथमान्यासन् तेषाकं महिमानस्सन्तयत्पूर्वे साक्षात् देवाः ॐ राजाधिराजाय प्रसयसाहिने नमो भजं वै श्रवणाय कुर्महे कामान् कामकामाय वैषम् आमेश्वरो वै श्रवणो ददातु राज वै श्रवणाय महाराजाय नमः ॐ स्वस्ति राज्यं भोज्यं स्वराज्यं वैराज्यं पारमेष्ठं राज्यं महाराज्यमाधिपत्यमयं समन्तपर्यामि सार्वभौम सार्वाधिकां दाता प्रार्थात् ओम नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् ओम महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् ओम सिंहाय विद्महे वज्रनखाय धीमहि तन्नः सिंहः प्रचोदयात् मन्त्रपुष्पाञ्जलिं समर्पयामि नमस्कारं करोमि कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना स्वाहा करोमि यद्यत् सकलं तस्मै नारायणाय समर्पयामि यदक्षरपदभ्रष्टं मात्राहीनं जयद्भवेत् तत्सर्वं ब्रह्मणां देव नारायण नमोऽस्तुते विसर्गबिन्दुमात्राणि पदपादाक्षराणि च न्यूनानि च रिक्तानि क्षमस्व भगवत्तम यत्करोमि यदश्नामि यज्जुहोमि ददामि यत्तपस्यामि पदमनुकरोमि तदर्पणं ब्रह्मार्पणं ब्रह्माग्नो ब्रह्मणावद ब्रह्मेवेन गन्तव्यं ब्रह्मकर्मसमाधिना अनन्तहीनं ज्ञानहीनं भक्तिहीनं जनार्दन यद्दुरङ्गमया देव परिपूर्णं तदस्तु मे कायश्चित्तान्यशेषाणि समप्रमाणकानि वै ज्ञानदेकामदेकानां कृष्णानुस्मरणं परम् श्रीकृष्ण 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 जगेश्वराय नमः सर्वं श्री योग लक्ष्मी राधिका समेत श्री भागवत नमस्तु।